श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चतुर्विंशत्यधिकशततमः सर्गः पूर्णे चतुर्दशे वर्षे पञ्चम्यां लक्ष्मणाग्रजः भरद्वाजाश्रमं प्राप्य ववन्दे नियतो मुनिम् सोऽपृच्छदभिवाद्यैनं भरद्वाजं तपोधनं शृणोषि कच्चिद् भगवन् सुभिक्षानमयं पुरे कच्चित् स युक्तो भरतो जीवत्यपि च मातर एवमुक्तस्तु रामेण भरद्वाजो महामुनिः प्रत्युवाच रघुश्रेष्ठं स्मितपूर्वं प्रहृष्टवत् आज्ञावशत्वे भरतो जटिलस्त्वां प्रतीक्षते पादुके ते पुरस्कृत्य सर्वं च कुशलं गृहे त्वां पुरा चिरवसनं प्रविशन्तं महावनं स्त्रीतृतीयं च्युतं राज्यात् धर्मकामं च केवलं पदातिं त्यक्त सर्वस्वं पितृनिर्वे निर्देशकारिणं सर्वभोगैः परित्यक्तं स्वर्गच्युत मिवामरम् दृष्ट्वा तु करुणापूर्वं ममासीत् समितिञ्जय कैकेयी वचने युक्तं वन्यमूलफलाशिनं साम्प्रतं तु समृद्धार्थं सपित्रगणबान्धवान् बान्धवं समीक्ष्य विजितारी च समाभूत् प्रीतिरुत्तमाम् सर्वं च सुखदुःखं ते विदितं मम राघव यत्त्वया विपुलं प्राप्तं जनस्थाननिवासिना ब्राह्मणार्थे नियुक्तस्य रक्षत सर्वतापसान् रावणेन हृता भार्या बभूवेयमनिन्दिता मारी च दर्शनं चैव सीतेन्मतनमेव च कबन्धदर्शनं चैव पम्पाभिगमनं तथा सुग्रीवेण च ते सख्यं यत्र वालीह तस्मया हतस्त्वया मार्गणं चैव वैदेह्या कर्मवातात्मजस्य च विदितायां च वैदेह्यां नलसेतुर्यता कृतः यथा चादीपिता लङ्का प्रहृष्टैर्हरियूतपैः सुपुत्रबान्धवात्मात्यः सबलसहवाहनः यथा च निहतः सङ्ख्ये रावणो बलदर्पितः यथा च निहते तस्मिन् रावणे देवकण्टके समागमश्च त्रिदशैर् यथा दत्तश्च ते वर सर्वं ममैतद्विदितं तपसा धर्मवत्सल सम्पतन्ति च मे शिष्य प्रवृत्तयाख्याः पुरीमित अहमत्यत्र ते दद्मि वरं शस्त्रभृताम्बर अर्ध्यं प्रतिगृहानेदं अयोध्यां श्वो गमिष्यसि तस्य तच्छिरसा वाक्यं प्रतिगृह्य नृपात्मजः बाडमित्येव संहृष्टः श्रीमान् वरयम् परमयाच्छत अकालफलिनो वृक्षाः सर्वे चापि मधुस्रवा फलान्यमृतगन्धीनि बहूनि विविधानि च भवन्तु मार्गे भगवन् अयोध्यां प्रति गच्छतः ततेति च प्रतिज्ञाते वचनात् समनन्तरम् अभवन् पातपास्तत्र स्वर्गपादपसन्निभाः निष्फला फलिनश्चासन् विपुष्पा पुष्पशालिन शुष्का समग्रपत्रास्ते नगाश्चैव मधुस्रवा सर्वतो योजनास्तिस्रो गच्छतामभवस्तदा ततः प्रहृष्टा प्लव गर्षभास्ते बहूनि दिव्यानि फलानि चैव कामादुपाश्नन्ति सहस्रशस्ते मुदान्विता स्वर्गज्जितो मुदेव
इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुर्विंशति अधिक शततमः सर्गः।